శ్రీ శ్రీనివాసం श्रीवेङ्कटेशं मनसा स्मरामि वषट्काराय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भूतभव्य भवत्प्रभवे नमः श्रीवेङ्कटेशं मनसा स्मरामि भूतकृते नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भूतभृते नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भावाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि भूतात्मने नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि परमात्मये नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि मुक्तानां परमाय गतये नमः श्रीवेङ्कटेशं मनसा स्मरामि अव्ययाय नमः श्री श्रीनिवासं श्रीवेङ्कटेशं मनसा स्मरामि